प्रयत्नपाशस्थिरचित्तदण्डे न शेषशस्त्रं बुद्धिमन्थनेन जनामृतं येन परं प्रदत्तं तस्मै नमस्तुभ्यमचिन्त्य शक्ते सर्वाणि शस्त्राणि मतप्रभेदान् धर्मांश सर्वान् विपरीतभावान् एकीचकर्थ स्वगुणप्रभावैर्यस्त्वं नमस्तुभ्यमचिन्त्य शक्ते जैनस्य प्रेमणः करुणाकृपादेर्भक्तेर्दयायाः समदर्शनस्य विश्वाससारल्यो महत्त्वमत्वक्षुधात्रीश स्वप्नभीनतनम् अभेदबुद्धेश्च सुनिर्भरस्य दुःश्रुतिश्चापि च दुर्दृष्टिः गुणान्तराणाञ्च सदा निधनो नमो नमस्तुभ्यमचिन्त्य शक्ते त्वं मे गुरुरक्षकतारकश्च त्वं मे गुरुसुन्नतिसाधकश्च अनन्तवश्यमनन्तभावैर्नमो नमस्तुभ्यमचिन्त्य शक्ते त्वयि प्रसन्ने जगति प्रसन्नाः सुरासुराः सर्वे मयि प्रसन्नाः क्रुद्धे त्वयि क्रोधमंस सर्वं नमो नमस्तुभ्यमचिन्त्य शक्ते वाराणसी यत्र पदं तव स्थितं गयादाया यत्र कनमिता स्थिता यतो यतस्ते गुणकीर्तनं गुरो सर्वाणि तीर्थानि ततस्ततो ध्रुवम् नमस्तुभ्यं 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 नमो नमः यस्त्वं करुणया देवो गुरुरूपेण शिक्षकः नमस्तुभ्यं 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 नमो नमः यस्त्वं करुणया देवो मातृरूपेण पालकः नमस्तुभ्यं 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 नमो नमः यस्त्वं करुणया देवो पितृरूपेण सर्जकः नमस्तुभ्यं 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 नमो नमः यस्त्वं करुणया देव पत्नीरूपेण मोहनः नमस्तुभ्यं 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 नमो नमः यस्त्वं करुणया देव पुत्ररूपेण नन्दनः नमस्तुभ्यं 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 नमो नमः यस्त्वं करुणया देव कन्यारूपेण शान्तिदः नमस्तुभ्यं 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 नमो नमः यस्त्वं करुणया देव बन्धुरूपेण सख्यदः नमस्तुभ्यं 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 नमो नमः यस्त्वं करुणया ब्रह्मण्य भेदे भेदभावदः नमस्तुभ्यं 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 नमो नमः यस्त्वं करुणया देवो भेदे च भेदभावदः नमस्तुभ्यं नमस्तुभ्यं त्वां नमामि पुनः पुनः अभिधस्त्वं मया सार्धं सर्वैश्चाहं त्वदर्चया त्वादनुग्रह समर्थ्यात् पापानि निखिलानि मे विदुरितानि नैर्मल्यं जातं चापि त्वदर्चया नमस्तुभ्यं नमस्तुभ्यं त्वां नमामि पुनः पुनः त्वयि स्थिते स्थितं विश्वं मति स्थितौ च तवार्चया नमस्तुभ्यं नमस्तुभ्यं त्वां नमामि पुनः पुनः निर्विकारेण विकृतरूपेण आत्मा प्रदर्शितः निष्कामश्च महाकामीरूपेण मोहनार्थकम् नमस्तुभ्यं नमस्तुभ्यं प्रणमामि पुनः पुनः अनिर्वाच्य विनिर्धार्य त्वां नमामि पुनः पुनः एषा गीता महाभावा भक्तिमुक्तिप्रदायिनी पठ्यते येन यत्नेन चैकाग्रेण मुमुक्षुना गुरुलोके मया सार्धं स्थतव्यं तेन निश्चितम्।